అన్నయ్య గారు ఎంఎం ప్రసాద్ గారు పంపించిన గణేశ పంచరత్న స్తోత్రాన్ని ఆలపిస్తున్నాను బంధుమిత్రులందరికీ నమస్కరిస్తూ ముదాకరాత్త మోదకం సదా విముక్తి సాధకం కళాధరావతం సకం విలాసిలోక రక్షకం అనాయకైక నాయకం వినాశితే పదైత్యకం నతాసుభాసునాశకం तं विनायकं न ते रातिभीकरं नवोदितार्कभास्वरं नमः सुरारिनिध्यरं न ताधिकापदुद्धरं सुरेश्वरं निधीश्वरं गजेश्वरं गणेश्वरं महेश्वरं तमाश्रये परात्परं निरन्तरम् समस्तलोकशङ्करं निरस्तदैत्यकुञ्जरं दरेतरोदरं वरं वरे भवत्रमक्षरं कृपाकरं क्षमाकरं मुदाकरं यशस्करं मनस्करं नमस्कृतं नमस्करोमि भास्वरम् अकिञ्चनार्तिमार्जनं चिरन्तनोक्तिभाजनम् पुरारिपूर्वनन्दनं सुरारिगर्वचर्वणं प्रपञ्चनाशभीषणं धनञ्जयादिभूषणं कपोलदानवारणं भजे पुराणवारणम् नितान्तकान्तदन्तकान्तिमन्तकान्तकात्मजम् अचिन्त्यरूपमन्तहीनमन्तराय कृन्तनम् हृदन्तरे निरन्तरं वसन्तमेव योगिनां महागणेशपञ्चरत्नमादरेण योऽन्वहं प्रजल्पतिप्रभातके हृदि स्मरन् गणेश्वरम् अरोगताम् अदोषताम् सुसाहितिं सुपुत्रतां समाहितायुरष्टभूतिमभ्युपैति सोचिरात् इति श्रीशङ्कराचार्यविरचितं गणेशपञ्चरत्नं सम्पूर्णम्